एकादश स्कंदः अथ चतुर्दशोऽध्यायः फ्रॉम श्लोका 32 श्री भगवानुवाच सम आसन आसीनः समकायो यथा सुखम् हस्तौ उत्सङ्ग आदाय स्वनासाग्रकृते क्षणः श्रीभगवानुवाच समासनमासीनः समकायो यथा सुखम् हस्तौ उत्सङ्गाधाय स्वनासाग्रकृते क्षणः प्राणस्य शोधये मार्गम् पूरकुम्भकरे चकैः प्राणस्य शोधये मार्गम् पूरकुम्भकरे चकैः विपर्ययेनापि शनैः अभ्यसे निर्जितेन्द्रियः विपर्ययेनापि शनैः अभ्यसे निर्जितेन्द्रियः विपर्ययेनापि शनैः अभ्यसे निर्जितेन्द्रियः प्राणस्य शोधये मार्गम् पूरकुम्भकरे चकैः विपर्ययेनापि शनैः अभ्यसे निर्जितेन्द्रियः तद्यविच्छिन्नमोङ्कारम् घण्टानादम् विसोर्णवत् प्रत्यविच्छिन्नमोङ्कारम् घण्टानादम् विसोर्णवत् प्रत्यविच्छिन्नमोङ्कारम् घण्टानादम् विसोर्णवत् प्राणेन उदीर्य तत्रात पुनः संवेशयेत् स्वरम् प्राणेन उदीर्य तत्राथ पुनः संवेशयेत् स्वरम् प्राणेन उदीर्य तत्राथ पुनः संवेशयेत् स्वरम् प्रत्यविच्छिन्नमोङ्कारम् घण्टानादम् विसोर्णवत् प्राणेन उदीर्य तत्राथ पुनः संवेशयेत् स्वरम् एवं प्रणव संयुक्तम् प्राणमेव समभ्यसेत् एवं प्रणव संयुक्तम् प्राणमेव समभ्यसेत् एवं प्रणव संयुक्तम् प्राणमेव समभ्यसेत् दशकृत्वस्त्रिशवनम् मासादर्वाग्जितानिलः दशकृत्वस्त्रिशवनम् मासादर्वाग्जितानिलः दशकृत्वस्त्रिशवनम् मासादर्वाग्जितानिलः एवं प्रणव संयुक्तम् प्राणमेव समभ्यसेत् दशकृत्वस्त्रिशवनम् मासादर्वाग्जितानिलः हृत्पुण्डरीकमन्तस्थम् ऊर्ध्वनालमधोमुखम् पुण्डरीकान्तस्थम् ऊर्ध्वनालमधोमुखम् पुण्डरीकान्तस्थम् ऊर्ध्वनालमधोमुखम् ध्यात्वा ऊर्ध्वमुखम् उन्निद्रम् अष्टपत्रम् सकर्णिकम् ध्यात्वा ऊर्ध्वमुखम् अष्टपत्रम् सकर्णिकम् ध्यात्वा ऊर्ध्वमुखम् अष्टपत्रम् सकर्णिकम् हृत्पुण्डरीकमन्तस्थम् ऊर्ध्वनालमधोमुखम् ध्यात्वा ऊर्ध्वमुखम् अष्टपत्रम् सकर्णिकम्
कर्णिकायान्यसे सूर्य सोमाग्नीन् उत्तरोत्तरम् वह्नि मध्ये स्वरे रूपम् ममैतध्यानमङ्गलम् समं प्रशान्तं सुमुखं दीर्घचारु चतुर्भुजम् सुचारु सुन्दर ग्रीवं सुकपोलं सुचिस्मितम् सुखपोलं सुचिस्मितं सुचारुसुन्दरग्रीवं सुखपोलं सुचिस्मितं समप्रशान्तं सुमुखं दीर्घचारुचतुर्भुजं सुचारुसुन्दरग्रीवं सुखपोलं सुचिस्मितम् समानकर्णविन्यस्त पुरन्मकरकुण्डलम् हेमाम्बरं घनश्यामं श्रीवत्स श्रीनिकेतनम् हेमाम्बरं घनश्यामं श्रीवत्सश्रीनिकेतनं समानकर्णविन्यस्तस्फुरन्मकरकुण्डलं हेमाम्बरं घनश्यामं श्रीवत्सश्रीनिकेतनम् शङ्खचक्रगदा पद्म वनमाला विभूषितम् नूपुरैः विलसत्पादं कौस्तुभप्रभयायुतम् युमत्किरीटकटक कटिसूत्राङ्गदायुतम् सर्वाङ्गसुन्दरं हृद्यं प्रसाद सुमुखे क्षणम् सर्वाङ्गसुन्दरं हृद्यं प्रसादसुमुखे क्षणम् कटिसूत्राङ्गदायुधम् सर्वाङ्गसुन्दरं हृद्यं प्रसादसुमुखे क्षणम् सुकुमारम् अभिध्यायेत् सर्वाङ्गेषु मनोदधत् इन्द्रियाणि इन्द्रियार्थेभ्यो
मनसा कृष्य तन्मनः इन्द्रियाणीन्द्रियार्थेभ्यो मनसा कृष्य तन्मनः इन्द्रियाणीन्द्रियार्थेभ्यो मनसा कृष्य तन्मनः बुद्ध्या सारथिना धीरः प्रणयेन्मयि सर्वतः प्रणयेन्मयि सर्वतः बुद्ध्याचारधिना धीरः प्रणयेन्मयि सर्वतः इन्द्रियाणीन्द्रियार्थेभ्यो मनसा कृष्य तन्मनः बुद्ध्याचारधिना धीरः प्रणयेन्मयि सर्वतः तत्सर्वव्यापकं चित्तम् आकृष्यैकत्र धारयेत् सर्वव्यापकं चित्तम् आकृष्यैकत्र धारयेत् तत्सर्वव्यापकं चित्तम् आकृष्यैकत्र धारयेत् नान्यानि चिन्तयेत् भूयः सुस्मितं भावयेन्मुखम् नान्यानि चिन्तयेत् भूयः सुस्मितं भावयेन्मुखम् नान्यानि चिन्तयेत् भूयः सुस्मितं भावयेन्मुखम् तत्सर्वव्यापकं चित्तम् आकृष्यैकत्र धारयेत् नान्यानि चिन्तयेत् भूयः सुस्मितं भावयेन्मुखम् तत्र लब्धपदं चित्तम् आकृष्य व्योम्नि धारयेत् तत्रलब्धपदं चित्तम् आकृष्य व्योम्नि धारयेत् तत्रलब्धपदं चित्तम् आकृष्य व्योम्नि धारयेत् तच्च त्यक्त्वा मदारोः न किञ्चिदपि चिन्तयेत् त्यक्त्वा मदारोः न किञ्चिदपि चिन्तयेत् त्यक्त्वा मदारोः न किञ्चिदपि चिन्तयेत् तत्र लब्धपदं चित्तम् आकृष्य व्योम्नि धारयेत् तच्च त्यक्त्वा मदारोः न किञ्चिदपि चिन्तयेत् एवं समाहितमतिः मामेव आत्मानमात्मनि एवं समाहितमतिः मामेव आत्मानमात्मनि एवं समाहितमतिः मामेव आत्मानमात्मनि विचष्टे मयि सर्वात्मन् ज्योतिर्ज्योतिषि संयुतम् विचष्टे मयि सर्वात्मन् ज्योतिर्ज्योतिषि संयुतम् विचष्टे मयि सर्वात्मन् ज्योतिर्ज्योतिषि संयुतम् एवं समाहितमतिः मामेव आत्मानमात्मनि विचष्टे मयि सर्वात्मन् ज्योतिर्ज्योतिषि संयुतम् ध्यानेन इत्थं सुतीव्रेण युञ्जतो योगिनो मनः ध्यानेन चित्तं सुतीव्रेण युञ्जतो योगिनो मनः ध्यानेन चित्तं सुतीव्रेण युञ्जतो योगिनो मनः सन्न्यासी अत्याशु निर्वाणम् द्रव्यज्ञानक्रिया भ्रमः सन्न्यासी अत्याशु निर्वाणम् द्रव्यज्ञानक्रिया भ्रमः सन्न्यासी अत्याशु निर्वाणम् द्रव्यज्ञानक्रिया भ्रमः ध्यानेन चित्तं सुतीव्रेण युञ्जतो योगिनो मनः
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 14 श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11